येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नव्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य विमुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं मुच्यते रौद्रागं बीजने पुण्ये लहर्तिरहर्तिरं तोष्णूयमानोक्तिगुणो विभुरः। एवम् इदानीं गतदिवसे वयं हलश्च इति सूत्रपर्यन्तं दृष्टवन्तः। हलश्च इति सूत्रस्य खञ् प्रत्ययविधायकं सूत्रं तावत्पर्यन्तम् अस्माभिः विवरणं कृतम्। द्विमार्गः समूहनी इति पर्यन्तम् अस्माकं चर्चा जाता। तदनन्तरं पुनः वयम् अग्रे गच्छामः। इदानीम् अग्रिमं सूत्रमस्ति निपातनमस्ति। अत्रापि अत्र अध्याय न्याय उद्याव संहाराश्च इति सूत्रमस्ति। अध्याय न्याय उद्याव संहाराश्च। अध्यायश्च न्यायश्च उद्यावश्च संहारश्च इतरेतरयोगद्वन्द्वः अध्याय न्यायोद्याव संहाराः इति प्रथमान्तं पदं च इति अव्ययम् इति द्विपदं सूत्रं तत्र। अग्रे एकवारं विवरणं पश्यामः। एतदस्ति अध्याय न्याय उद्याव संहार आधार उद्याव संहार। अच्छा, तत्र अत्र किञ्चित् संहार च इति दृश्यते। अत्र सूत्रं किञ्चित् भिन्नं दृश्यते। अध्याय न्याय उद्याव संहाराश्च इति दृश्यते। तत्र एवमस्ति, तत्र एकः मतभेदः तत्र अस्ति। काशिकायां स्वरूपं भिन्नमस्ति सूत्रस्य, सिद्धान्तकौमुद्यां सूत्रस्य स्वरूपं भिन्नमस्ति। कारणं तस्य अन्तः अधः इदम् एकं वार्तिकमस्ति। पश्यतु, अत्र अवहार आधारावयाना उपसंख्यानम् इति एकं वार्तिकम्। तत्र केचन शब्दाः सन्ति। तत्र किं किमस्ति? अवहार आधार आवाय इति त्रयाणां शब्दानां निपातनं वार्तिकद्वारा तत्र सिद्धान्तकौमुदी मध्ये वार्तिकस्य उल्लेखः अस्ति। तत्र काशिकाकारः किं कृतवान्? एतद् स्वीकृत्य अवहाराधार आवायानाम् उपसंख्यानम् इत्यत्र वार्तिकात् आधार आवायावः इति अंशं स्वीकृत्य सूत्रे तद् योजितवान्। तदेव अध्याय न्याय उद्याव संहार आधार आवायाश्च इति तत्र सूत्रं दृश्यते। इति सूत्रस्य स्वरूपे भेदः अस्ति। तस्य कारणमेव पश्यतु, अत्र उच्चारणं तु संहाराश्च इति पर्यन्तमेव। अष्टाध्याय्याम् एवमेव सूत्रमस्ति, परन्तु अत्र काशिकाकारः एतस्य किञ्चित् पृथक् तत्र कृतवान् अस्ति। अनन्तरं तत्र अवहारः इति तत्र एकः शब्दः इतोपि अस्ति वार्तिके। तर्हि सः शब्दः चकारग्रहणेन तत्र इतरशब्दानामपि ग्रहणम् इति कृत्वा
तत्र अवहारशब्दस्य कृतवान् अस्ति। काशिकायाम् एतत् तस्य वैशिष्ट्यमस्ति। तावद् तद् एक विषयः अत्र स्मर्तव्यः अस्ति। सूत्रस्य स्वरूपे काशिकायां कौमुद्यां भेदः अस्ति। अत्र पश्यतु, अत्र भवन्तः एतावत्पर्यन्तमेव संहाराश्च इति पर्यन्तमेव द्रष्टुं शक्नुवन्ति। अत्र तु अधिकमस्ति इति अस्ति। करणाधिकरणयोः च अनन्तरं पुंसि खन्य कृत् इति एतत् सर्वम् अनुवर्तते यथा पूर्वं। प्रत्ययः परश्च अद्युदात्तश्च धातोः करणाधिकरणयोः इति करणाधिकरणयोः इति अधिकारः अस्ति। अध्यायादयः शब्दाः खञन्ताः निपात्यन्ते इति उक्तम्। अत्र एते शब्दाः निपात्यन्ते। अध्यायादयः शब्दाः खञन्ताः तत्र निपात्यन्ते। पुंसि संज्ञायां के प्राप्ते खञ् विधीयते। अहलन्तार्थम् आरम्भः। कारणं खञ् प्रत्ययः हलन्तधातूनां भवति। अत्र हलन्त इति विषयः नास्ति। अत्र अन्ये धातवः भवन्ति। तर्हि तत्र वयं पश्यामः कथमस्ति इति। एकैकं शब्दं तत्र पश्यामः। एतेन सूत्रेण के शब्दाः निपात्यन्ते तत् कथमस्ति इति वयं पश्यामः। तत्र प्रथमः शब्दः अस्ति अध्यायः इति शब्दः। प्रथमः शब्दः अध्यायः। अध्यायः इति प्रसिद्धः शब्दः। अधीयते अस्मिन् इति अध्यायः। अधीयते अस्मिन् इति अध्यायः। तत्र तस्य विवरणमस्ति। अधीयते अस्मिन् इति अधि उपसर्गपूर्वक इङ् धातु। इङ् अधि उपसर्गपूर्वक इङ् धातोः अयं शब्दः निष्पद्यते। खञन्तशब्दः। अधि इ एतत् सर्वं दृष्टम् अस्माभिः। अधि इ तस्मात् अनेन सूत्रेण खञन्त शब्दः निपात्यते। अधि इ आ तत्र आयादेशः भवति। अधि आय अध्याय इति भवति। तत्र पश्यतु एवम् अधि इति उपसर्गः। अत्र अधि इ अन्य इति भवति। गुणः भवति अधि ए भवति। अधि ए आ भवति। क्षम्यतां, गुणः न, वृद्धिः भवति। अचो यणिति इति वृद्धिः भवति। तत्र ऐ आ भवति। तर्हि अधि ऐ आय आय इति भवति। एवं भवति। इकोयणचीति यणादेशे अध्याय इति भवति। सुप्रत्ययरुत्ते विसर्गे अध्यायः इति भवति। अध्यायः इति अध्ययनं करोति इत्यर्थे, अध्ययनं करोति इत्यर्थे अध्यायः इति शब्दः भवति। अध्ययनं करोति इति तत्र अर्थः भवति। अध्यायः इति सुप्रत्ययरुत्ते विसर्गे। एवमेवं नियन्ति उद्यवन्ति संहरन्ति अनेन इति विग्रहः। तत्र त्रयाणामपि एकत्र दत्तमस्ति। नियन्ति उद्युवन्ति संहरन्ति अनेन। नियन्ति अनेन इति उद्युवन्ति अनेन अनन्तरं संहरन्ति अनेन इति त्रयः शब्दाः। नियन्ति नि पूर्वक इण धातु। नियन्ति नियन्त्रणं करोति इत्यर्थे न्यायः इति शब्दः निष्पद्यते। नि पूर्वक इण गतौ इति धातु। नि पूर्वक इण गतौ इति धातु। नियन्ति अनेन इति न्यायः। नियन्ति अनेन इति न्यायः। नि पूर्वक इण धातु। नियन्ति अनेन अनेन मार्गेण नयति इति न्यायः इति तदर्थमस्ति खलु। न्यायः इति तस्य आशयः एव अस्ति। न्यायः इति मार्गः न्यायः।
काशिकायां तु नीयते अनेन इति कर्मणि कृतमस्ति। नीयते अनेन इति अस्ति तत्र काशिकायां किञ्चित् भेदः अस्ति इति तत्र दृश्यते। पश्यतु अत्र नीयते अनेन इति अस्ति। नियन्ति अनेन इति न तत्र कर्मणि कृतमस्ति। नीयते अनेन इति कर्मणि विग्रहमस्ति। तर्हि अनेन सूत्रेण तत्र नी न्यायः इति शब्दः निष्पद्यते। तत्र नि इ अ न्यायः इति भवति। यथा पूर्वं नि इ तत्र यथा पूर्वं नि इति भवति, अधि इत्यस्य स्थाने नि इति भवति। न्याय इति शब्दः निष्पद्यते। यु मिश्रणामिश्रणयोः इति धातु। यु मिश्रणामिश्रणयोः इति धातु। तस्माद् उद्यावः मिश्रणं करोति, मिश्रितम् इत्यादि अर्थे उद्यावः उत् उपसर्गपूर्वक यु धातु। उत् उपसर्गपूर्वक यु धातु। उत् यु आ इति भवति। उत् भवति, यु भवति, कन्य आ कन्य निपात्यते। तर्हि उत् यु इ यु आ इति भवति। तत्र उकार यु इत्यस्य यौ इति भवति। उत् अचोनिति इति वृद्धि भवति चेत् यौ इति भवति, आ इति भवति। आवादेशः भवति। आवादेशः भवति चेत् उत् याव इति भवति। उत् याव इति भवति। उत् याव इति भवति चेत् झलां जश्वन्ते इति सूत्रेण जस्त्वं भवति, दकारः भवति, उद्याव इति भवति। तस्मात् सुप्रत्यये रुत्वे विसर्गे उद्यावः इति भवति रूपम्। अनन्तरमस्ति तृतीयम् उदाहरणमस्ति संहारः। समपूर्वक हृण्यहरणे इति धातु। समपूर्वक हृण्यहरणे इति धातु अस्ति। संहारः इति रूपं भवति। खञ्प्रत्ययान्तः शब्दः संहारः। सम हृ अर्थः स्पष्टः। संहरन्ति अनेन, संहरन्ति अनेन इति तत्र संहारः। संह्रियन्ते अनेन इत्यपि तत्र विग्रहः दत्तः अस्ति। पश्यतु अत्र संह्रियन्ते अनेन इति संहारः इति काशिकायां, सिद्धान्तकौमुद्यां संहरन्ति अनेन इति अस्ति। संहारः इति एवमेव समहृ अ अचोनिति इत्यादि यथा पूर्वं भवति। वार्तिकमस्ति तत्र अवहार आधार आवायानाम् उपसंख्यानम् इति वार्तिकम्। तत्र अवहार आधार आवायानाम् उपसंख्यानम् इति अस्ति। अवहारः अव पूर्वक हृ धातु, तस्माद् अवहारः इति शब्दः निष्पद्यते। तत्र अवहारः इति साक्षात् अव हृ, अव पूर्वक हृ धातु। हृ धातोः अवहार इति शब्दः अनेन वार्तिकेन। वार्तिकस्य अर्थः स्पष्टः। अवहारः आधारः आवायः इति घञन्तशब्दाः निपात्यन्ते इति उक्तम्। पश्यतु, अवहारः आधारः आवायः येषां घञन्तानां निपातनस्य उपसंख्यानम् इत्यर्थः। एतदपि योजनीयम् इति सूत्रेण। यदा सूत्रे अन्ये शब्दाः उक्ताः सन्ति, तत्र अध्याय इत्यादि न्याय इत्यादि, तेन सह अवहार आधार आवायः एते अपि योजनीयाः। एते शब्दाः अपि तत्र योजनीयाः इति तस्य कथनस्य आशयः। तर्हि एवं आहारः अवहारः आधारः अनन्तरम् आवायः। प्रथमशब्दः अव इति उपसर्गपूर्वक हृ धातोः अवहारः इति शब्दः निष्पद्यते। अवहारः इति अवहारः इति प्रथममस्ति।
तदनन्तरं पुनः द्वितीयः शब्दः प्रथमम् अवहारः, तदनन्तरं तद् किञ्चित् युद्धसम्बन्धी शब्दः अस्ति। सैन्यानाम् अवहारः इत्यादि, सैन्यानां मूव्मेण्ट् इत्यादि अर्थे तस्य प्रयोगः भवति। स्थानान्तरनयने सैन्यानां युद्धस्थानादिति अवहारः इति तत्र तस्य एवमस्ति प्रयोगस्य अर्थः। द्वितीयः शब्दः आधारः, तत्तु वयं जानीमः। आध्रियन्ते अस्मिन् इति आधारः। आध्रियन्ते अस्मिन्, आध्रियन्ते अस्मिन् इति तत्र अधिकरणार्थे अस्ति, अधिकरणार्थे अस्ति। तदनन्तरं पुनः अवहारः इति चौर्ये अपि अवहारः इति शब्दस्य प्रयोगः अस्ति। चौर्यं तस्मिन् अर्थेपि अवहारः इति प्रयोगः अस्ति। पुनः आवायः इति शब्दः अस्ति। आवायः, आवायः इति तत्र आ उपसर्गपूर्वक वेञ् धातु, आ उपसर्गपूर्वक वेञ् धातोः आवायः इति शब्दः भवति। आवायः इति वेञ् धातु एतस्मात् पूर्वम् आगतमस्ति, वयं दृष्टवन्तः। वेञ् तन्तुसन्ताने पश्यतु, आवाय यदा वयं वयनं कुर्मः इति वदामः खलु, यदा तन्तुसन्तानं, यदा वस्त्रनिर्माणम् इत्यादिकं यत् करोति तदेव आवायः इति उच्यते। तस्य भावार्थे आवायः इति प्रयोगः भवति। एवं त्रयः शब्दाः। अव उपसर्गपूर्वक हृधातोः अवहारः, आङ् आध्रियन्ते इति आङ् उपसर्गपूर्वक धृधातोः आधारः, आङ् पूर्वक वेञ् धातोः आवायः इति शब्दत्रयम् अनेन वार्तिकेन निपात्यन्ते इति शब्दत्रयम्। अत्र अवहार आधार आवायानाम् उपसंख्यानम् इति वार्तिकम्। एतत् सर्वं निपातनमस्ति, खञ्जन्तशब्दाः निपात्यन्ते। अग्रिमं सूत्रम् उदङ्गो अनुदगे, उदङ्गो अनुदगे इति अस्ति। तत्र अग्रिमं सूत्रम् उदङ्गः अनुदगे इति शब्दद्वयं तत्र। न उदगम् अनुदगम्, न उदगम् अनुदगम् अस्मिन् इति अनुदगे इति तत्रापि अधिकरणार्थे अस्ति। अधिकरणार्थे अयं प्रयोगः भवति। तत्र पश्यतु अग्रिमं सूत्रम् उदङ्गोऽनुदगे, करणाधिकरणयोः च पुंसि खन्य कृत् इत्येते सर्वे तत्र, एते सर्वे तत्र यथापूर्वं भवति। उत् उपसर्गपूर्वक अञ्च धातु अस्ति, उदङ्ग इति शब्दः। उदङ्ग इत्युक्ते उत् उपसर्गपूर्वक अञ्च धातु, उत् उपसर्गपूर्वक अञ्च धातोः अयं शब्दः निष्पद्यते। उदङ्गः उत् उपसर्गपूर्वक अञ्च धातोः खन्यप्रत्ययशब्दः निपातितः भवति। अत्रापि निपातनमेव अस्ति विषयः। तस्मिन् अर्थे उदङ्गः, यत्र तत्र उदकशब्दस्य सम्बन्धः नास्ति चेत् उदङ्गः अनुदगे इति उक्तम्। उदङ्ग इति निपात्यते। अनुदगविषयस्य तत्र जलसम्बन्धी विषयः नास्ति चेत्, वस्तुतः जलसम्बन्धी विषयः इत्युक्ते उदङ्गः इत्युक्ते एक भाण्डमस्ति, भाण्डमस्ति तद् वस्तुतः। घृतोदङ्गश्चर्ममयं भाण्डम् इति अस्ति। अर्थात् तस्य अर्थः कः इत्युक्ते घृतम् उदच्यते उद्ध्रियते अस्मिन् इति घृतोदङ्गः चर्ममयं भाण्डम् इति अस्ति। पश्यतु अत्र दत्तमस्ति। वस्तुतः उदङ्गो नाम एक थैली, यथा बैग् विशेषः। कीदृश बैग् भवति तत्? तत्र चर्ममयं भाण्डम् इति अस्ति, चर्मणा निर्मितं भाण्डम्। तत् किं करोति? घृतम् उदच्यते, अर्थात् घृतं स्वीकृत्य स्थापयति, उद्ध्रियते अस्मिन् इति घृतोदङ्गः
घृतोदङ्गः तत्र जलसम्बन्धः नास्ति। यदि जलं तादृशं स्थापयति चेत् घृतोदङ्गः इति न भवति, उदङ्जनः इति भवति। तत्र उदङ्गशब्दः न निपात्यते, तत्र साक्षात् उदञ्जनः इति भवति। तदेव तत्र प्रत्युदाहरणम् अनुदगे इति दत्तमस्ति। यदि उदगं जलं स्वीकर्तुं यदि पात्रं भवति, भाण्डं भवति चेत् तद् उदङ्गः इति न उच्यते, उदञ्जनः इत्युच्यते। घृतादिकं स्वीकर्तुं यत् पात्रं भवति जलं विहाय अन्यत् किमपि, जलं विहाय अनुदगे इति उक्तं। जलं विहाय अन्यत् किमपि उद्ध्रियते उदच्यते तर्हि उदङ्ग इति शब्दः भवति। शब्दस्य अर्थः भाण्डं। कीदृशं भाण्डं? चर्मणा निर्मितं भाण्डविशेषः। चर्मणा निर्मितः भाण्डविशेषः तत्र किमस्ति? उदङ्गः इति शब्दः। व्युत्पत्ति एवं भवति। व्युत्पत्ति तत्र घृतम् उदच्यते, तत्र घृतोदङ्गः इति भवति। उत्त उपसर्गपूर्वक अञ्ज धातु। अञ्ज धातु वयं पूर्वं दृष्टवन्तः। अञ्ज धातोः विषये वयं जानीमः। अञ्चु उत्त उपसर्गः, उत्त उपसर्गपूर्वक कः धातुः भवति? अञ्च धातुः भवति। एतदस्ति एवमस्ति धातु अञ्चु इति अस्ति, परन्तु तत्र एवं भवति, तत्र प्रक्रियायां तु अञ्च इति भवति, अञ्च इति भवति, रैट्। उद अञ्च इति अस्ति, उदञ्च, तस्मात् खञ्प्रत्ययः निपात्यते इति उक्तं। खञ्प्रत्ययः निपात्यते, खञ्प्रत्ययः निपात्यते चेत् आ भवति, एवम् उदञ्ज इति भवति। उदञ्ज इति भवति चेत् तत्र चकारस्य स्थाने किं भवति? चजोः कु भिण्यतोः इति सूत्रेण तत्र कुत्वं भवति? ककारः भवति। ककारः भवति। ककारः भवति चेत् उत्त अनन्तरम् अङ्क इति भवति। उद अङ्क इति भवति नास्ति, कारण अत्र चकारस्य स्थाने ककारः भवति, स्वाभाविकं ञकारस्य स्थाने ङकारः भवति, वयं जानीमः। तत्र किं भवति? तत्र नकारस्य अञ्च ञकारः वस्तुतः तत्र नकारः अस्ति मूलतः। नकारस्य ञकारः दृश्यते चेदपि अञ्च इत्यत्र नकारः अस्ति, तत् सन्धि नकार। तर्हि तस्य नष्टपदान्तस्य चलि इति अनुस्वारः, अनुस्वारस्य यै परसवर्णः इति परसवर्णः, तर्हि उत्त अङ्क इति भवति। तदनन्तरं पुनः किं भवति? ङकारः भवति, अनन्तरं तत्र जस्त्वं भवति। जस्त्वं भवति चेत् उदङ्क इति भवति। एवं प्रातिपदिकं भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे उदङ्कः इति शब्दः अत्र निपात्यते, रैट्। घृतोदङ्कः, घृतशब्देन सह तस्य समासः भवति, षष्ठी तत्पुरुषसमासः। घृतस्य उदङ्कः घृतोदङ्कः इति भवति। घृतस्य उदङ्कः घृतोदङ्कः इति तत्र किं भवति? समासः भवति। एवं चर्ममयं भाण्डम् इत्यर्थः। अनुदगे इति किम्? उदगः अञ्चन, उदगस्य अञ्चनः इति भवति। उदञ्जनः, उदगस्य उदञ्जनः, उदगोदञ्जनः। तत्र किं नास्ति? अनेन सूत्रेण प्रत्ययादिकं नास्ति। तत्र उदङ्गशब्दस्य तथा नास्ति। उद उपसर्गपूर्वक अञ्च धातोः खञ् प्रत्ययः न भवति। तत्र अञ्चनः इति लुट् प्रत्ययान्तः शब्दः। अञ्चनः इति लुट् प्रत्ययः भवति खलु। यत्र नकारः दृश्यते अन्ते सामान्यतः लुट् प्रत्ययः भवति। कारणं तत्र लुट् प्रत्ययः भवति चेत् यु इत्यस्य स्थाने युवोरनागौ इति अनादेशः, तर्हि अञ्चनः उदञ्चनः, उद अंच उद अंच ल्यु यु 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 इत्यस्य स्थाने अन आदेशः, तर्हि उद अंच अन उदञ्जन इति शब्दः भवति। परन्तु उदगविषयः अस्ति चेत् तस्मादेव
अनुतगे इति सूत्रे किमर्थम् इति प्रश्नः पृष्टः। तस्य उत्तरम् उक्तं। तत्र अनुतगे इति अति उदकवाची शब्दः अस्ति। यदि उदकवाची शब्दः अस्ति चेत् अयं नियमः न भवति इत्यर्थः। उदङ्कः इति न भवति, उदञ्जनः इति भवति इत्यर्थः। एतावदस्ति तस्य विवरणम्। अग्रिमं सूत्रं जलमानायः इति अग्रिमं सूत्रम्। जालमानायः इति अग्रिमं सूत्रं। जलं न जालं। जालमानायः इति अस्ति। जालम् आनायः इति द्विपदं सूत्रं। जालम् आनायः इति तत्र द्विपदं सूत्रं। जालमिति प्रथमान्तम्, आनायः इति प्रथमान्तम्। अत्रापि समानः विषयः। जालः, जालः इति वयं जानीमः, नेट्, जालः। जालम् इति अर्थे गम्यमाने किं भवति? यदा तत्र आङ्पूर्वक नी धातोः खञ् प्रत्ययः निपातितः भवति, आनायः इति शब्दस्य सिद्धिः भवति। आनायः, आनायः इति अर्थे जालं चेत् भवति। जालम् इत्यर्थः। यदा मत्स्यानां बन्धनादिकं कर्तुं यत् जालस्य विनियोगं करोति, मत्स्यबन्धनादिकं कर्तुं, सः विषयः अत्र अस्ति। तदेव तत्र उक्तम्, आनीयन्ते मत्स्यादयः अनेन इति आनायः इति अस्ति। आनायः, आनीयन्ते मत्स्याः, आनीयन्ते मत्स्याः इति आनायः, आनायो मत्स्यानाम् इति अस्ति। अत्र पश्यतु, आनायः इति निपात्यते काशिका। आनीयन्ते मत्स्यादयः अनेन इति आनायः जालमिति वदति। अर्थात् यदा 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 जलाद् मत्स्यानां ग्रहणं कर्तुं यस्य उपयोगं करोति तदस्ति जालं, जालमिति उच्यते। तत्र जालं, तस्मिन् अर्थे आनायः इति शब्दः। आनायः इति शब्दः आ उपसर्गपूर्वक नी धातु अस्ति। आ उपसर्गपूर्वक नी धातु एवं प्रक्रियायाम् एवं भवति। आ नी खञ्, अन्य सर्वं यथा पूर्वम्। आ भवति, अनन्तरं नै भवति, अनन्तरम् आ भवति। नै इत्यस्य आयादेशः भवति आ नाय अ, आनाय इति भवति। तस्मात् सुप्रत्ययरुक्ते विसर्गे आनायः इति शब्दः भवति। आनायः इत्युक्ते जालम् इत्यर्थः। आनायः जालम्। जालमिति किमर्थम् इति प्रश्नः दलप्रयोजनं दर्शयति। तत्र पृच्छति किं जालमिति किमर्थम् इति। तत्र सूत्रे उक्तं जालेतर अर्थे, जालार्थं जालम् इति अर्थं विहाय अन्येषु अन्यः अर्थः भवति चेत् तत्र आनयः इति भवति। तत्र खप् प्रत्ययः भवति। तत्र खप् प्रत्ययः भवति। तत्र तु किं न भवति? खञ् प्रत्ययः न भवति। आनयः इति खप् प्रत्ययान्तः शब्दः। तत्र खप् प्रत्ययः भवति। प्रत्ययः तु समानः एव दृश्यते, आ नी आ, परन्तु तत्र एवमस्ति, तत्र गुणः भवति। आ इति भवति सार्वधातुक अर्थधातुकयोः इति गुणः भवति। कारणं खञ् नास्ति खलु, ञित् नास्ति। ञित् अस्ति चेत् अचो ञिणिति इति भवति, अन्यथा एवं भवति, एवं भवति। आ न आ, अयम् आ खप् प्रत्ययः सार्वधातुक अर्थधातुकयोः इति गुणः। तर्हि आनय इति भवति, आनय। तस्मात् सुप्रत्ययरुक्ते विसर्गे तत्र एवं भवति। अयं कः शब्दः? खप् प्रत्ययान्तः शब्दः भवति। खप् प्रत्ययान्तः शब्दः। अयं शब्दः अकारः यदस्ति तद् एकवारं नोट् कृत्वा स्थापनीयं भवद्भिः। अहं केवलं लेखनस्य सरलतायै केवलं प्रत्ययस्य अनुबन्ध लोपोत्तरं यदस्ति तद् लिखामि। भवतां तु भवतां पुस्तके नोट्बुक् मध्ये भवता तु पूर्णं लेखनीयं भवति, अन्यथा आ इति एव लिखन्ति। आ इति कति प्रत्ययाः आगताः, सर्वेषाम् अनुबन्धलोभानन्तरम् आ एव भवति। तर्हि तद् भवतां नोट् करणीयं, मया तु केवलं दर्शनाय एवं करिष्यामि। एवं एतावत्पर्यन्तं तदस्ति। जालमानायः इति अस्ति।
जालमानायः। तदनन्तरम् अग्रिमं सूत्रमस्ति खनो घच इति अग्रिमं सूत्रं। खन धातु इदं सूत्रं खनः ख च चकारग्रहणेन तत्र प्रत्ययद्वयं तत्र भवति। चकारात् खञ् प्रत्ययः भवति। खन धातोः भावार्थे खन धातोः करणे अधिकरणार्थे क्षम्यतां भाव खन धातोः करणार्थे अथवा अधिकरणार्थे किं भवति ख प्रत्ययः भवति इति उक्तम्। ख इति लुप्तप्रथमा खनः खञ् स्यात् खनः खञ् स्यात् खश्च इत्यर्थः सूत्रार्थः एवं भवति। खनः खञ् स्यात् अथवा खश्च इत्यर्थः। तत्र एवमस्ति। तत्र एकः विषयः अस्ति चर्चायां पश्यामः वयम् इदानीम् अग्रे इदानीम् अत्र पश्यामः। खनः खच खनः इति पंचमी एकवचनं ख इति लुप्तविभक्तिकं तत्र च इति अव्ययम्। पश्यामः तत्र एवमस्ति खकारः इत्यस्ति तत्र खनु धातु खनु धातोः किं रूपं भवति तत्र उदाहरणाय आ उपसर्गपूर्वक तत्र खनु धातु आ उपसर्गपूर्वक खनु धातोः ख प्रत्ययः भवति। प्रथमं ख प्रत्ययः भवति। ख प्रत्ययः भवति चेत् आखन इति भवति मिलित्वा आखन इति भवति एकं रूपम्। एतद् कीदृशमस्ति ख प्रत्ययान्तः ख प्रत्ययः भवति चेत् ख प्रत्ययः एवं भवति। खञ् प्रत्ययः भवति चेत् किं भवति खञ् प्रत्ययः भवति चेत् आ न पुनः खञ् प्रत्ययः आ इत्येव अवशिष्यते खञ् प्रत्ययः। तर्हि तत्र किं भवति आ उपसर्गपूर्वक आ खनो खच इति आखनः खञ् प्रत्ययः भवति चेत् उपधा वृद्धिः भवति चेत् तत्र किं भवति आ न इति रूपद्वयम्। आखन इत्यपि खप् प्रत्ययः परे अस्ति चेत् किं भवति आखन इति भवति। खञ् प्रत्ययः परे अस्ति चेत् आखानः इति भवति। तत्र यदा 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 एतस्य आशयः नाम यत्र येन खनति खननं करोति तस्मिन् अर्थे आखनः इति शब्दः खन्ति इति वदति हिन्दी भाषायाम् आखनः इति यत् किञ्चित् उपकरणविशेषः इव। तत्र आखनः इत्यपि अस्ति आखन्यते अनेन इति अस्ति। आखन्यते अनेन इति आखन इति शब्दः आखनति अनेन इति खननसाधनम् इत्यर्थः। खननस्य कुद्दालादि ततोपि किञ्चित् पिकाक्स् इत्यादिकं वदति खलु तादृश कश्चन उपकरणविशेषः आखनः इति। आखनति अनेन इति किं भवति आखन अथवा आखान इति भवति। अत्र एतस्मिन् उदाहरणे एकः विषयः चर्चितः अस्ति तत् किञ्चित् द्रष्टव्यमस्ति। पश्यतु अत्र खित्करणम् अस्ति। खित्करणं तत्र एवमस्ति सामान्यतः खप् प्रत्ययः यदा क्रियते तस्य कश्चन लाभः इत्युक्ते किं भवति खित्करणलाभः नाम सामान्यतः चजोः कु खिण्यतोः इति हित्करणेन तत्र कुत्वं भवितुम् अर्हति। अत्र कुत्वविषयः नास्ति। अत्र कुत्वं तु न भवति। कुत्वस्य विषयः नास्ति। कारणं तर्हि खित्करणस्य
विशेषतया किमपि प्रयोजनं न दृश्यते खनु धातोः विषये। तत् खनु धातोः खञ् प्रत्ययकरणेन वा खप् प्रत्ययकरणे वा तत्र खकारग्रहणं तदनुबन्धः लुप्यते, परन्तु अनुबन्धः लुप्यते चेदपि तत्र निष्प्रयोजनम् अनुबन्धः न भवति। अनुबन्धकरणं तु कुत्रचित् स्वरार्थं वा अथवा अन्य विधिनिमित्तं वा तत्र किमपि कारणं तु स्यादेव। वृथा एतत् न भवति। किं न भवति? केवलम् अनुबन्धकरणम् आचार्यः टैम् पास् न करोति। केवलम् एक अनुबन्धं स्थापयित्वा अत्र भवतु खकारः अन्यत्र भवतु ककारः इति नास्ति। तत्र विशेषम् उद्देशं मनसि निधाय एव आचार्यः किं करोति? अनुबन्धकरणं करोति। अत्र विशेषतया न दृश्यते किमपि। तदेव खित्करणं व्यर्थमिव दृश्यते। तर्हि तत् ज्ञापकं भवति। व्यर्थः इव दृश्यते, तदन्यत्र ज्ञापकं भवति। किं ज्ञापकं भवति? खित्करणम् अन्यतोऽप्ययमिति ज्ञापनार्थम् इति अस्ति। अर्थात् खनु धातोः विषये नास्ति। यत्र खित्करणेन प्रयोजनं भवति तादृशधातुभ्यः अपि खकारः अपि भवति, खञ् प्रत्ययः अपि भवति, खप् प्रत्ययः अपि भवति इति। तदेव खित्करणम् अन्यतोऽपि अयमिति ज्ञापनार्थम्। अन्यतोऽपि अयमिति ज्ञापनार्थम् इत्युक्ते येभ्यः धातुभ्यः घित् परे यत्किमपि कार्यं भवति तादृशधातुभ्यः अपि खप् प्रत्ययः भवति इत्यर्थः। तदा कर्तुं शक्यते, स्वातन्त्र्यमस्ति। अर्थात् यदा उदाहरणाय पश्यताम्, अहम् एकम् उदाहरणं दर्शयामि। अत्र तद् उदाहरणमस्ति। किं? पश्यतु, भजेः भगः पदम् इति अस्ति। अत्र पश्यतु, भज्यते अनेन इत्यर्थे भज धातु अस्ति। भज्यते अनेन इत्यर्थे भज धातु। भज धातोः विषये एवमस्ति। अत्र शब्दः प्रसिद्धः अस्ति, भगः इति शब्दः प्रसिद्धः अस्ति। भज धातोः अस्ति। अत्र भज इति अस्ति। पश्यतु, भज धातोः यदि खित् प्रत्ययः परे अस्ति चेत् अत्र चजोः कुघिण्यतोः इति तत्र कुत्वं भूत्वा भगः इति शब्दस्य सिद्धिः भवति। तर्हि अत्र किं ज्ञातव्यम्? अत्र खित्करणेन प्रयोजनमस्ति। यत्र यत्र खित्करणेन प्रयोजनमस्ति तादृशेभ्यः धातुभ्यः किं भवतु इति आचार्यस्य मतं? खप् प्रत्ययः भवतु इति कृत्वा आचार्यः तत्र खनु धातोः पुरतः तत्र खप् प्रत्ययः स्थापितः आचार्यः। तत्र व्यर्थमस्ति, परन्तु तस्य अन्यप्रयोजनम् अस्माभिः ऊह्यम् इत्यर्थः। तद् एवम् आचार्यः कथयति। तस्य लाभः नाम यत्र यत्र घित्करणेन प्रयोजनमस्ति तत्र तत्र किं भवति? खप् प्रत्ययः भवति इति आशयः। तत्र अनेन सूत्रेणैव तद् भवति। अर्थात् तत्र किं भवति? तेन भजेः भगः इति भवति। तेन तत्र ज्ञापनेन भज धातोः अपि खनो घच इति सूत्रेण तत्रापि खप् प्रत्ययः भवति। अत्र खनु धातुः नास्ति। तथापि अनेन ज्ञापकेन एवं भवति। ज्ञापकसिद्धिः अस्ति। अत्र ज्ञापकेन अत्र अयं नियमः भवति, ज्ञापयति आचार्यः। तस्मात् अत्र खनु धातुः नास्ति चेदपि खणः खनो घच इति सूत्रेण तत्र किं भवति? तत्र प्रत्ययः भवति। तर्हि तत्र पश्यतु, ख इति भवति, तत्र भज आ इति भवति। चजोः कु घिण्यतोः इति जकारस्य स्थाने कुत्वं भवति चेत् तत्र किं भवति? भग इति भवति, आ भवति, मिलित्वा भग इति भवति। तस्मात् भगः इति भवति। भजेः भगः करणार्थे अस्ति अत्र। एवमेवं पद धातोः अपि अस्ति। पद धातोः किं भवति? तत्र पद धातोः खित्करणेन तत्र पद धातोः अनेन सूत्रेण एव भवति। किमर्थमिति? पद धातोः
पूर्वम् उक्तमस्ति एकं सूत्रं खप् प्रत्ययः संज्ञायां खप् प्रायेण इति पुंसि तेन करोति चेत् पुल्लिङ्गे एव प्रयोगः भवति परन्तु अत्र खित्करणेन अत्र खप् प्रत्ययकरणेन अनेन सूत्रेण खप् प्रत्ययः क्रियते तत् पुल्लिङ्गे एव भवति इति नियमः नास्ति पूर्व उदाहरणं यदा पुंसि संज्ञायां खप् प्रायेण इति सूत्रमस्ति तेन वयं यदि खप् प्रत्ययं कुर्मः तत्र एकः नियमः अस्ति तत्र पुल्लिङ्गे एव अयं शब्दः भवति परन्तु अनेन सूत्रेण क्रियते खप् प्रत्ययः तर्हि त्रिषु लिङ्गेषु अपि तत्र प्रयोगः भवति तस्य एवं नियमः नास्ति किं नियमः कः नियमः नास्ति तत्र पुल्लिङ्गे एव करणीयम् इति नास्ति अत्र लिङ्गसम्बन्धी नियमः नास्ति तत्र तस्मात् अनेनैव सूत्रेण अत्र पदशब्दात् तत्र किं भवति अनेन सूत्रेण पद ख पद आ इति भवति किं भवति पद इति भवति नपुंसकलिङ्गं भवति सुप्रत्ययः सुप्रत्ययस्य अम आदेशः पूर्वरूपं तर्हि किं भवति पदम् इति शब्दः भवति पदम् इति पदधातोः अनेन सूत्रेण खप् प्रत्यये पदम् इति शब्दः पदम् एवमस्ति एवमेवं खलसञ्चये इति अस्ति खलसञ्चये पश्यतु खलसञ्चये इति अधिकरणे खप् प्रत्ययः खल इत्यादि खलसञ्चये इति अस्ति तत्र अधिकरणार्थे अस्ति खल्यन्ते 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 सञ्चीयन्ते यत्र यत्र धान्यानि अस्मिन् इति खलः खलः इति सः खलः करोति दुर्वृत्तम् इति खलः नास्ति अयं शब्दः खलिहान् इति अस्ति खलु यत्र यत्र खलेभुसम् इति समासे वयं दृष्टवन्तः खलेभुसम् इति खलः इति यत्र यत्र क्षेत्रात् धान्यानि स्वीकृत्य आनीय यत्र स्थापयन्ति तत् स्थानम् इति खलः खलः खलेभुसम् यदा पुरातनकालेषु ग्रामेषु तदा दृश्यन्ते ग्रामेषु तादृशं स्थानं भवन्ति तत्र सम्यक् गोबर् इति तत्र एतत् गोमयादिकं स्थापयित्वा तत्र सम्यक् कृत्वा स्थापयन्ति तत्र धान्यानि आनीय स्थापयन्ति तस्य नाम अस्ति खलः इति तस्य विग्रहवाक्यमस्ति खल्यन्ते खल्यन्ते इत्युक्ते सञ्चीयन्ते खल्यन्ते सञ्चीयन्ते धान्यानि अस्मिन् इति खलः खलः तत्रापि खप् प्रत्ययः भवति तत्रापि अनेन सूत्रेण तत्र खलु धातोः खप् प्रत्ययः खल आ खल इति भवति तर्हि खल इत्यादि तदनन्तरं पुनः अस्ति तत्र एकं वार्तिकमस्ति पुनः खनेर्डडरेकेकबका वाच्या इति तत्र एकं वार्तिकं खन धातु खन धातोः करणार्थे अधिकरणार्थे च करणार्थे अधिकरणार्थे च किं भवति इति उक्तं तत्र के प्रत्ययाः भवन्ति ड डर इक इकवक तदेव खनेः ड डर इक इकवक इति चत्वारः प्रत्ययाः भवन्ति वार्तिकमस्ति चत्वारः प्रत्ययाः अनेन वार्तिकेन विधीयन्ते खनेः ड डर इक इकवक पश्यतु अत्र ड डर इक इकवक येषां चतुर्णां द्वन्द्वः तत्र ड इत्यस्य डकारस्य लोपः भवति चेत् अ इति अवशिष्यते डर इत्यत्र अर इति अवशिष्यते इक अनन्तरम् इकवक तर्हि एवमेवं शब्दाः अपि चत्वारः शब्दाः भवन्ति पश्यतु ड प्रत्यये आखः डर् प्रत्यये आखरः इक प्रत्यये आखनिकः
इकवक प्रत्यय आघनिकवकः एते खनित्रवचनाः इति खनित्रमिति तदेव पिकाक्स् खनित्रमिति पिकाक्स् तदेव तस्य पर्याय तस्य शब्दाः आखः आखरः एवं भवति आ उपसर्गपूर्वक खनु धातु आ उपसर्गपूर्वक खनु धातु भवति तस्मात् डप् प्रत्ययः भवति चेत् डकारः इत् भवति चेत् अ इष् इति अवशिष्यते डित् अस्ति इति कृत्वा टेः इति सूत्रेण तत्र किं भवति डित् अस्ति इति कृत्वा टेः इति सूत्रेण टिलोपः भवति चेत् आ उ आ इति भवति तर्हि आख इति रूपं भवति आख इति भवति प्रथमं रूपम् एवं भवति द्वितीयं रूपमस्ति किम् आ खन इति डर् इत्यत्र डर् इत्यत्र डर् इति अस्ति डर् इत्यत्र अकार डकारस्य लोपे भवति चेत् किं भवति अर इति भवति अर इति भवति डर आ तदनन्तरं ख अनन्तरम् अर इति मिलित्वा आ खर एतदपि एवं शब्दः भवति सुप्रत्ययः पुनः आ खन इक इति भवति मिलित्वा तत्र किमपि नास्ति आ खनि इति भवति सुप्रत्ययः आखनिकः इकवक इति भवति चेत् आ खन इकवक इति भवति तत्र मिलित्वा किं भवति आ खनि क व क इति भवति आकनिकवक आखनिकवक इति भवति तस्मात् सुप्रत्ययः आखनिकवकः एवं चत्वारः तत्र शब्दाः अनेन वार्तिकेन तत्र निष्पाद्यन्ते आखः आखरः आखनिक अनन्तरम् आखनिकवक एते सर्वे खनित्रवचनाः खनित्रवचनाः इति खनित्र इति तस्य पर्यायशब्दाः भवन्ति एवं तर्हि एतावत्पर्यन्तं तस्य विषयः समाप्तः इदानीं करणाधिकरणयोः इत्यस्य अधिकारः अत्र समाप्तः वयं पूर्वं दृष्टवन्तः ईषदुस्सुषु कृच्छ्राकृच्छ्रेषु कृच्छ्राकृच्छ्रार्थेषु खल् इति सूत्रपर्यन्तं तत्र किं भवति इति उक्तवन्तः एतस्य अधिकारः भवति इति करणाधिकरणयोः इति सूत्रस्य विवरणं भवति तत्र तावत्पर्यन्तम् अस्ति इति वयं पूर्वं दृष्टवन्तः तदिदानीं समाप्तम् इदानीं खल् प्रत्ययविधायकं सूत्रं खल् प्रत्ययः भावार्थे कर्मार्थे च भवति वयं जानीमः वयं पूर्वं पठितवन्तः तयोरेव कृत्यक्तखलर्थाः इति पूर्वकृतन्तप्रकरणे कृतन्तकृत्यप्रकरणे वयम् आरम्भसमये कृतन्तप्रकरणस्य आरम्भकाले तत्र अहं पाठितवान् आसं ये पूर्वं तत्र आसन् ते जानन्ति तयोरेव एतत् पश्यतु तयोरेव कृत्यक्तखलर्थाः इति सूत्रं तत्र आगतमस्ति तत्र खलर्थाः इति शब्दः खल अनन्तरं खलः अर्थः इव अर्थः येषाम् तस्मिन् समये अहम् उक्तवान् खल् प्रत्ययानां विवरणम् अग्रे भविष्यति उत्तरकृतन्ते इति सः विषयः इदानीम् अत्र आगतः अस्ति खल् प्रत्ययविधायकं सूत्रमस्ति एतत् खल् प्रत्ययविधायकं सूत्रं
ईषदुස්සुषु कृच्छ्राकृच्छ्रार्थेषु खल् इति सूत्रम्। ईषदुस्तुषु कृच्छ्राकृच्छ्रार्थेषु खल्। एवं तस्य उच्चारणम्। ईषदुस्तुषु कृच्छ्राकृच्छ्रार्थेषु खल्। तत्र एवमस्ति, ईषत् अनन्तरं दुस् अनन्तरं सु इति। ईषच्च दुश्च सुश्च तेषाम् इतरेतरद्वन्द्वः ईषदुस्सवः ईषश्च दुश्च सुश्च ईषदुस्सवः तेषु इति ईषदुस्तुषु इति तत्र सप्तमी बहुवचनं अस्ति। कृच्छ्राकृच्छ्रार्थेषु कृच्छ्रं च अकृच्छ्रं च तयोः इतरेतरयोगद्वन्द्वः कृच्छ्राकृच्छ्रे तौ अर्थौ येषां ते कृच्छ्राकृच्छ्रार्थाः तेषु कृच्छ्राकृच्छ्रार्थेषु इति विग्रहवाक्यं। पुनरपि वदामि। कृच्छ्रं च अकृच्छ्रं च कृच्छ्राकृच्छ्रे तौ अर्थौ येषां ते इति बहुव्रीहि कृच्छ्राकृच्छ्रार्थाः तेषु कृच्छ्राकृच्छ्रार्थेषु ईषदुस्तुषु इति सप्तम्यन्तं कृच्छ्राकृच्छ्रार्थेषु इति सप्तम्यन्तं खल् इति प्रथमान्तं त्रिपदं सूत्रम्। त्रिपदं सूत्रमस्ति। तत्र पश्यामः वयम् अनेन सूत्रेण करणाधिकरणयोः इति निवृत्तं। तदा उक्तवान् पूर्वमेव, एतावत्पर्यन्तमेव अस्ति तन्निवृत्तम्। ईषत् दुस् सु इत्येतेषु उपपदेषु कृच्छ्राकृच्छ्रार्थेषु, कृच्छ्राकृच्छ्रार्थः इति सुखेन दुःखेन इत्यर्थे भवति। कृच्छ्रम् इत्युक्ते सुखेन, अकृच्छ्रम् इत्युक्ते दुःखेन इत्यर्थः। हल् प्रत्ययः भवति इति। तदा कृच्छ्रम् इति दुःखं, तद्दुरः विशेषणम्। अकृच्छ्रम् इत्युक्ते सुखं, तदितरयोः विशेषणम् इति अस्ति। तदा कृच्छ्रम् इत्युक्ते दुःखं, कष्टम् इत्यर्थः। अकृच्छ्रम् इत्युक्ते सुखम् इत्यर्थः। तस्मिन् अर्थे तत्र खल् प्रत्ययः भवति। खल् प्रत्ययः सुखदुःखार्थे भवति। तत्र सन्दर्भानुसारम् अस्माभिः तत्र अर्थः स्वीकरणीयः सामान्यतः। यदा उदाहरणाय तत्र पश्यतु, तत्र खल् इत्यत्र खकारः इत् भवति, लकारः इत् भवति, अत्र अवशिष्यते अकारः। अकारः एव अत्रापि अवशिष्यते। अन्ततो गत्वा पश्यामः वयं, यदा कृच्छ्रे दुष्करः इत्यर्थे तत्र तत्र वयम् अत्र पश्यतु एकवारं। करणाधिकरणयोरिति निवृत्तं येषु दुःखसुखार्थेषु उपपदेषु खल् स्यात् इत्यपि उक्तं। येषु इत्युक्ते ईषदुस्तुषु सुखदुःखार्थेषु उपपदेषु खल् स्यात् इति। तत्र उपपदं यदा भवति तयोरेव इति भावे कर्मणि च अस्य प्रयोगः खल् प्रत्ययः भवति चेत् भावार्थे भवति अथवा कर्मार्थे भवति इति उक्तं। कृच्छ्रे दुष्करः कटो भवता इति उदाहरणं। दुष्करः इति शब्दः, दुष्करः कटो भवता, दुःखेन क्रियते इति दुष्करः, दुःखेन क्रियते इति दुष्करः। तत्र दुष्करः इति दुर् इति अस्ति। भवद्वारा तत्र किं भवति? कटनिर्माणं कष्टकरम् इति तस्य आशयः। कटनिर्माणं कष्टतरम् इति तस्य आशयः। ईषत्करः, ईषत्करः इति दुःखार्थे अस्ति, कृच्छ्रार्थे अस्ति। ईषत्करः क्षम्यतां, दुष्करः, दुष्करः कटो भवता इति उक्तं। तर्हि तस्य प्रक्रिया तु एवमेवं भवति।
तत्र दुस इति भवति खलु तत्र दुस पूर्वक कृ धातु भवति दुस पूर्वक कृ धातोः अयं शब्दः भवति एवमस्ति दुस इति अस्ति तत्र सूत्रे अस्ति दुस्सुषु इति दुस कृ धातु तस्मात् खल् प्रत्ययः खल् प्रत्ययः भवति चेत् तत्र किं भवति अकारः अवशिष्यते खल् इत्यस्य अकारः अवशिष्यते अन्यत् सर्वं लुप्यते तर्हि दुस कृ अनन्तरम् आ इति भवति दुस कृ आ अर्धधातुक सार्वधातुक अर्धधातुकयोः इति गुणः भवति तर्हि दुस कार्य इति भवति ऋकारस्य गुणे कार्य आ कर सकारस्य षत्वं तत्र आर्धधातुकगुणः तत्र किं भवति सकारस्य तत्र षत्वं भवति चेत् तत्र किं भवति दुष्कर इति भवति तस्मात् सुप्रत्यये विसर्गे दुष्करः इति भवति एवमेवम् अन्येपि शब्दाः द्रष्टव्याः भवन्ति एवमेवं समानं भवता ईषत्करः इति अस्ति अत्र ईषत् इति भवति चेत् ईषत् कृ खल् ईषत्करः इति शब्दः निष्पद्यते ईषत्करः इति तदनन्तरं सुकरः सु इति उपसर्गः भवति चेत् सुकरः इति भवति तत्र एकं वार्तिकमपि अस्ति तत्र निमिमीलियां खलचोरात्वं नेति वाच्यम् इति अस्ति तत्र एवमस्ति वार्तिकस्य अर्थः नी पूर्वक मी अनन्तरं ली इति त्रयः धातवः तदेव निमिमीलियाम् इति अस्ति नी धातु नी पूर्वक मी धातु अनन्तरं ली धातु एतेभ्यः खल् प्रत्ययः अनन्तरम् अच् प्रत्ययः च परे भवति चेत् आकार आदेशः न भवति इति अस्ति अर्थात् अत्र आकार आदेश विधायकं सूत्रमस्ति यदा मिनाति मिनोति दीङां ल्यपि च इति एकं सूत्रमस्ति मिनाति मिनोति दीङां ल्यपि च इति एकं सूत्रं तत्सूत्रं किं भवति आत्वविधायकं सूत्रमस्ति अहं दर्शयामि यदा अत्र एवमस्ति नि उपसर्गपूर्वक नि इति उपसर्गः नि उपसर्गपूर्वक मी धातु अत्रापि ईषत् इति उपपदमपि अस्ति ईषत् इति उपसर्गपूर्वकमस्ति ईषत् एवं भवति नि मि इति भवति तस्मात् खल् प्रत्ययः भवति इति अहं पश्यतु एवम् अस्ति प्रक्रिया एवमस्ति ईषत् नि मि खल् इति भवति खल् इत्यस्य अकारः भवति अत्र किं भवति अत्र नि इति उपसर्गस्य स्थाने तत्र निमि तत्र नि मि इत्यस्य इकारस्य स्थाने किं भवितुमर्हति मिनाति मिनोति दीङां ल्यपि च इति सूत्रेण अत्र मी इत्यस्य स्थाने आकारः भवितुमर्हति अत्र मी इत्यस्य इकारस्य स्थाने आत्वं भवितुमर्हति अनन्तरं भवन्तः तत् सूत्रं द्रष्टुं शक्नुवन्ति सूत्रमस्ति मिनाति मिनोति दीङां ल्यपि च इति सूत्रं तेन सूत्रेण अत्र आत्वं भवितुमर्हति तद् आत्वं न भवति इति तस्य निषेधः क्रियते अनेन वार्तिकेन खलचोः आत्वं न खल् प्रत्यये परे अच् प्रत्यये परे च यद् आत्वं विहितमस्ति तद् आत्वम् अत्र
न भवति इति अत्र विवरणं। तर्हि अत्र आत्वं न भवति चेत् तत्र किं भवति? इ नि मि आ तत्र ईषत् पश्यतु ईषत् ईषत् नि मि इत्यस्य गुणः भवति। गुणः भवति चेत् मे अनन्तरम् अयादेशः तर्हि मय इति भवति। एवं भवति ईषत् नि मय। तकारस्य नकारे किं भवति? ईषन् नि म य इति भवति। एवं भवति ईषन्निमय। एवं भवति ईषन्निमय इति शब्दः भवति। अन्यानि उदाहरणानि एवमेवं द्रष्टव्यानि। दुष्प्रमयः सुविलयः इति किञ्चित् विवरणं करिष्यामि अग्रे। इदानीं वयम् अद्य अत्र तिष्ठामः। वयम् अत्र अद्य समापयामः। दृश्यते शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग्।